द्वाविंशः सर्गः अवधिविधानम् सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां यथा यथा शान्त्वयिता वश्य स्त्रीणां तथा तथा यथा यथा प्रियं वक्ता परिभूतस्तथा तथा संनियच्छति मे क्रोधं त्वयि काम समुत्थितः द्रवतो मार्गमासाद्य हयानिव सुसारथिः कामकामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिन् स्वनुक्रोशः स्नेहश्च किल जायते एतस्मात् कारणान् त्वां घातयामि वरानने वदार्हामवमानार्हां मिथ्या प्रव्रजिते रतां परुषाणि वाक्यानि यानि यानि ब्रवीषि मां तेषु तेषु वदो युक्तः तव मैथिली दारुणः एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधः संभ्रम संयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासौ रक्षितव्यो मे यो वदिस्ते मया कृतः तदशयन मारोह मम त्वं वरवर्णिनि द्वाभ्यामूर्ध्वं तु मासाभ्यां भर्तारं मामनिच्छतीं मम त्वां प्रातराशार्थे सूदाश्चेत्स्यन्ति कण्ठशः तां दर्ज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्यास्ता विषेतुर्विकृते क्षणाः ओष्ठप्राकारैरपरा नेत्रैर्वक्त्रैस्तथा पराः सीतामाश्वासयामासुः तर्जितां तेन रक्षसा ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाचात्महितं वाक्यं वृत्तशौण्डीर्यगर्वितम् नूनं न ते जनः कश्चित् अस्ति निःश्रेयसे स्थितः निवारयति यो न त्वां कर्मणोऽस्मात् विगर्हितात् मां हि धर्मात्मनः पत्नीं सचीमिव सचीपतेः त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापि कः राक्षसादम रामस्य भार्याममिततेजसः उक्त्वानसि यत्पापं क्व गदस्तस्य मोक्ष्यसे यथा तृप्तश्च मातङ्गः ससश्च सहितो वने तथा द्विरदवत्रामः त्वं नीच सशवत् स्मृतः स त्वमिक्ष्वाकुनाथं वै क्षिपन्निगणलज्जसे चक्षुषोर्विषयं तस्य न तावदुपगच्छसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गळे क्षितौ न पतिते कस्मान् मामनार्य निरीक्षितः तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मां ते न जिह्वा पापशीर्यते असन्देशात्तु रामस्य तपसच्चानुपालनात् न त्वां कुर्मी दशग्रीव भस्मार्गतेजसा नापहर्तुमहं शक्या तस्य रामस्य धीमतः विधिस्तव वधार्थाय विहितो नात्र संशयः शूरेण दणदभ्रात्रा बलै समुदितेन च अपोह्य रामं कस्माद्धि दारशौर्यं त्वया कृतम्